अथ 47 सर्गः। तस्मिन् प्रविष्टे लङ्कायाम् कृतार्थे रावणात्मजे राघवम् परिवार्याथ ररक्षुर्वानरर्षभाः हनुमानङ्गदो नीलः सुषेणः कुमुदो नलः गजो गवाक्षो गवयः शरभो गन्धमादनः जाम्बवान् ऋषभस्कन्धो रम्भः शतबलिः पृथुः व्यूढानीकाश्च यत्ताश्च द्रुमानादाय सर्वतः वीक्षमाणा दिशः सर्वास्तिर्यगूर्ध्वम् च वानराः तृणेष्वपि च चेष्टत्सु राक्षसा इति मे निरे रावणश्चापि संहृष्टो विसृज्येन्द्रजितम् सुतम् आजुहाव ततः सीता रक्षणी राक्षसीस्तदा राक्षस्यस्त्रिजटा चापि शासनात्तमुपस्थिताः ता उवाच ततो हृष्टो राक्षसी राक्षसाधिपः हताविन्द्रजिताख्यातवैदेह्या रामलक्ष्मणौ पुष्पकम् तत्समारोप्य दर्शयध्वम् रणे हतौ यदाश्रयादवष्टब्धा नेयम् मामुपतिष्ठते सोऽस्या भर्ता सह भ्रात्रा निहतो रणमूर्धनि निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली मामुपस्थास्यते सीता सर्वाभरणभूषिता अद्य कालवशम् प्राप्तम् रणे रामम् स लक्ष्मणम् अवेक्ष्य विनिवृत्ता सा चान्याम् गतिमपश्यति अनपेक्षा विशालाक्षी मामुपस्थास्यते स्वयम् तस्य तद्वचनम् श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्तास्तथेत्युक्त्वा जग्मुर्वै यत्र पुष्पकम् ततः पुष्पकमादाय राक्षस्यो रावणाज्ञया अशोकवनिकास्थान्ताम् मैथिलीम् समुपानयन् तामादाय तु राक्षस्यो भर्तृशोकपराजिताम् सीतामारोपयामासुर्विमानम् पुष्पकम् तदा ततः पुष्पकमारोप्य सीताम् त्रिजटया सह जग्मुर्दर्शयितुम् तस्यै राक्षस्यो रामलक्ष्मणौ रावणश्चारयामास पताकाध्वजमालिनीम् प्राघोषयत हृष्टश्च लङ्कायाम् राक्षसेश्वरः राघवो लक्ष्मणश्चैव हताविन्द्रजितारणे विमानेनापि गत्वा तु सीता त्रिजटया सह ददर्श वानराणाम् तु सर्वम् सैन्यम् निपातितम् प्रहृष्टमनसश्चापि ददर्श पिशिताशनान् वानरांश्चाति दुःखार्तान् रामलक्ष्मणपार्श्वतः ततः सीता ददर्शोभौ शयानौ शरतल्पगौ लक्ष्मणम् चैव रामम् च विसञ्ज्ञौ शरपीडितौ विध्वस्तकवचौ वीरौ विप्रविद्धशरासनौ सायकैः छिन्न सर्वाङ्गौ शरस्तम्भमयौ क्षितौ तौ दृष्ट्वा भ्रातरौ तत्र प्रवीरौ पुरुषर्षभौ शयानो पुण्डरीकाक्षौ कुमाराविव पावकी शरतल्पगतौ वीरौ तथा भूतौ नरर्षभौ दुःखार्ता करुणम् सीता सुभृशम् विललापः भर्तारमनवद्याङ्गी लक्ष्मणम् चासिते क्षणा प्रेक्ष्य पांसुषु चेष्टन्तौ रुरोद जनकात्मजा स बाष्पशोकाभिहता समीक्ष्यतौ भ्रातरौ देवसुतप्रभावौ वितर्कयन्ती निधनम् तयोः सा दुःखान्विता वाक्यमिदम् जगाद इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 47 सर्गः।